येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। श्रोत्रार्हन्ति च नैर्गुण्यैर्महर्षिभिरहर्दिवं तोष्टूयमानोक्तगुणो विभुर्विजयकेतनम्। इदानीं वयं वर्गस्य आरम्भं कुर्मः। ह्यस्तनविषयः अनुवर्तते। वयं धातूनां विषये प्रत्ययानां विषये इदानीं सामान्यं परिचयं प्राप्तवन्तः। केचन भवन्तः जानन्ति, केचन न जानन्ति। निरञ्जन, हरि ओम्। हरि ओम्। भवन्तः म्यूट् कुर्वन्तु कृपया। सर्वेषां म्यूट् आल् करोतु, अनन्तरं अस्तु। भवन्तौ यदा एकनिमेषः। भवान् इतोपि एकस्यापि सिम्रन् तस्यापि को-होस्ट् करोतु। तर्हि कोऽपि एकः द्रष्टुं शक्नोति। मम एका सूचना वर्गारम्भात् पूर्वं कृपया भवन्तः शृण्वन्तु। एतत् पूर्णं रेकार्डिङ्ग् भवति। तेन कारणेन कृपया भवन्तः तत्र भवतां मैक् सामान्यतः म्यूट् मध्ये स्थापयन्तु इति। वीडियो आन् स्थापयन्तु, मैक् म्यूट् स्थापयन्तु। अस्तु। तत्र एवमस्ति। एकनिमेषम्, अहं मम स्क्रीन् शेर् करिष्यामि। एकनिमेषम्। वयं ह्यः एतावत्पर्यन्तं दृष्टवन्तः। इतः वयम् अग्रे गच्छामः। तत्र एवमस्ति, वयं तव्यत् प्रत्ययानां विषये ह्यः चर्चाम् आरब्धवन्तः। तस्मिन् विषये अद्य वयं पूर्णं कुर्मः। तत्र ह्यः अहम् उक्तवान् यथा तव्यत् इति तव्यत् विषये पूर्वमेव सूचितं। तत्र द्वयोः अपि परिनिष्ठितं रूपम् इत्युक्ते पूर्णप्रक्रियाः भूत्वा यत् यः शब्दः भवति सिद्धरूपं भवति, तं सिद्धरूपं तु समानमेव भवति। इत्युक्ते परिनिष्ठितं रूपं समानं भवति। तत्र केवलं तकारः एकः अस्ति, इत्संज्ञकः भवति, तत् स्वरनिमित्तम् अस्ति। सकर्मकेभ्यः धातुभ्यः कर्मार्थे तव्य अनन्तरं तव्यत् प्रत्ययः भवति इति वयं पठितवन्तः। अकर्मकेभ्यः धातुभ्यः भावार्थे तव्यत् अनन्तरं तव्यत् प्रत्ययः भवति। कर्मार्थे विद्यमानस्य तव्यत् प्रत्ययान्तस्य त्रिषु लिङ्गेषु प्रयोगः भवति। भावार्थे विद्यमानस्य तव्यत् प्रत्ययान्तस्य नपुंसि प्रयोगः भवति इति एतदपि अस्माभिः दृष्टं। तदनुसारं वयं तत्र धातूनां विषये वयं पूर्वं दृष्टवन्तः। आकारान्तधातवः के भवन्ति, इकारान्त इति सर्वं दृष्टं। तदाधारेण आकारान्तधातुभ्यः यदि तव्यत् प्रत्ययः भवति चेत् कथं रूपसिद्धिः भवति, तत्र प्रातिपदिकम् अनन्तरं पार्श्वे तु अहं पुल्लिङ्ग स्त्रीलिङ्ग नपुंसकलिङ्गानां रूपाणि परिनिष्ठितरूपाणि अपि तत्र दत्तवान् अस्मि। कारणं तत् त्रिषु लिङ्गेषु कर्मणि त्रिषु लिङ्गेषु तत्र रूपं भवति कर्मणि प्रयोगे। पातव्य इति प्रथमकोष्टके तत्र प्रातिपदिकमस्ति,
द्वितीये कोष्टके तत्र त्रिषु लिङ्गेषु तस्य प्रयोगः अस्ति। पातव्यः इति पुल्लिङ्गे, पातव्य इति स्त्रीलिङ्गे, पातव्यम् इति नपुंसकलिङ्गे। तर्हि एवं दा धातु था धारणपोषणयोः धातूनाम् अर्थविवरणं धातुपाठे किमस्ति इति यदा अहं कृतन्तप्रकरणस्य सिद्धान्तकौमुदी प्रकरणस्य आरम्भं करोमि प्रतिधातूनां धातुपाठस्य तद् विवरणं करिष्यामि। शक्यते चेत् भवन्तः धातुपाठस्य किञ्चित् डौन्लोड् वा तत् किमपि कृत्वा स्थापयतु, तेन किञ्चित् लाभाय भवति। अन्यथा तत्र वयं तत् कुतः प्राप्नुवन्ति इति मम छात्राः तद् तत्र गणे स्थापयन्ति, भवन्तः ततः कर्तुं शक्नुवन्ति कुतः एतत् सर्वं प्राप्नोति इति। अस्तु, हा तव्य इति हातव्य, ज्ञातव्य इति ज्ञातव्य इत्यादि रूपाणि तत्र भवन्ति इति वयम् एतं भागं वयं ह्यः दृष्टवन्तः। केवलं विषय अद्यतन विषयप्रवेशाय अहम् एतत् उक्तवान्। अग्रे गच्छामः। अग्रे एवमस्ति, इकारान्ताः धातवः तत्र भवन्ति। इकारान्तधातूनां विषये तत्र किञ्चित् वैशिष्ट्यं, तदनुसारं कथं रूपसिद्धिः भवति इति एकवारं वयं पश्यामः। तत्र एवमस्ति, पश्यतु, इकारस्य गुणः भवति, तद् वयं पूर्वं दृष्टवन्तः। इकारस्य गुणः भवति ये भवति एकारस्य अचिपरे अय इति आदेशः भवति। यदा एचोयवायावः इति एकं सूत्रं सन्धिप्रकरणे तद् वयं पठितवन्तः। इकारस्य गुणः भवति, तदनन्तरम् एकारस्य अच्परे स्वरे परे अय इति आदेशः भवति इति सामान्यनियमः। तर्हि तत्र पश्यतु, जि इति अस्ति, जि इत्यस्य तव्य, जि इत्यस्मात् तव्य इति भवति। तव्य इति भवति चेत् तत्र इ इत्यस्य गुणः भवति, तर्हि जे भवति, जेतव्य इति भवति। यदि तत्र स्वरः भवति, तत्र यदा श्री इत्यस्ति तत्र पुनः तव्य, तत्र इडागमः भवति, तत्र श्रेय इति भवति, इ भवति, तर्हि श्रेय भवति, श्रयितव्य इति रूपं भवति। रूपसिद्धिविषये भवन्तः इदानीं मा चिन्तयतु, केवलं रूपाणि पश्यन्तु। रूपसिद्धिविषये वयम् अग्रे सूत्रसहितं यदा पठामः तदा पश्यामः। तत्र एवमस्ति, पश्यतु, पुल्लिङ्गे जेतव्यः, जेतव्यौ, जेतव्याः। स्त्रीलिङ्गं तत्र कथं भवति, जेतव्या, जेतव्ये, जेतव्याः। नपुंसकलिङ्गे जेतव्यं, जेतव्ये, जेतव्यानि इति रूपाणि भवन्ति। इकारान्ताः धातवः, तत्र इकारस्य गुणः भवति इति अन्ये केचन धातवः तत्र दत्ताः सन्ति। तत्र जितव्य, जेतव्य तस्य त्रिषु लिङ्गेषु रूपं दत्तम्। अनन्तरं श्रीतव्य, श्रयितव्य तस्य त्रिषु लिङ्गेषु रूपं दत्तमस्ति। श्रयितव्यः, श्रयितव्य, श्रयितव्यम् इति। क्षि इति तव्य, क्षेतव्य, तत्र पुनः स्मि इति धातु, स्मि इति धातु भवति चेत् तव्य, स्मेतव्य, श्वि इति तव्य भवति, तत्र श्वयितव्य भवति। कुत्रचित् इ भवति, कुत्र न भवति इत्यादिकं सिद्धान्तकौ। ईकारान्त धातवः एतेन पठनचयः भवति। यदा पि धातु, पि धातोः तत्र पेतव्यम् इति रूपं भवति। पेतव्य, पेतव्या, पेतव्यम् इति। प्री धातु भवति, प्रीत प्रेतव्य इति रूपं भवति। क्री धातु क्रेतव्य इति रूपं भवति। डी धातु भवति डयितव्य इति रूपं भवति। भी धातु भवति भेतव्य इति रूपं भवति। प्री धातु भवति ह्रेतव्य इति रूपं भवति। ईकारान्त धातुभ्यः कथं तत्र रूपसिद्धिः भवति इति विषयः अत्र उक्तः अस्ति। तर्हि तदनुसारम् अत्र तेषां तत्र सिद्धरूपमपि दत्तमस्ति। यत्र केवलं नपुंसकलिङ्गमेव दत्तमस्ति, तत्र भवद्भिः अवगन्तव्यम् अयं प्रयोगः भावार्थे भवति इति। भावार्थे तु नपुंसकलिङ्गे एकवचनं रूपं भवति। तेन कारणेन तत्र त्रिषु लिङ्गेषु रूपाणि न दत्तानि सन्ति। उकारान्तधातूनां कश्चन नियमः। उकारान्तधातूनां विषये वयं पूर्वं दृष्टवन्तः। उकारस्य गुणः भवति इति उक्तम्। उकारान्तधातुः भवति तर्हि तत्र उकारस्य किं भवति, यदा तव्यप्रत्यये परे तत्र प्रत्ययेषु परे तत्र उकारस्य गुणः भवति। तत्र ओ इति भवति। पुनः ओकारस्य यदि स्वरे परे तत्र किं भवति,
अव इति आदेशः भवति यदि स्वरः परे अस्ति चेत्, अन्यथा ओकारः भवति इति। यदा उदाहरणाय हु इति धातु, हु धातु ततः तव्य इति प्रत्ययः, हु इति उकारान्त धातु, हु इति उकारान्त धातु अस्ति इति कृत्वा तत्र उकारात् पुनः किं भवति, तत्र ओकारः गुणः भवति। गुणः भवति चेत् हु इति हो इति भवति। हो इति भवति चेत् तत्र हो प्लस् तव्य होतव्य इति प्रातिपदिकं भवति। होतव्य इति प्रातिपदिकं भवति। तत्र पश्यतु, तस्य त्रिषु लिङ्गेषु अपि कर्मणि प्रयोगे रूपाणि भवन्ति। कथं? तत्र पुल्लिङ्गे तु होतव्यः, होतव्यौ, होतव्याः इति रूपं भवति। स्त्रीलिङ्गे होतव्या, होतव्ये, होतव्याः इति रूपं भवति। नपुंसकलिङ्गे होतव्यं, होतव्ये, होतव्यानि इति रूपं भवति। अन्ये केचन उकारान्त धातवः यावत् शक्यं भवन्तः यदि एतादृश धातूनां किञ्चित् नोट् कृत्वा भवन्तः स्थापयितुं शक्नुवन्ति, भवते लाभाय भवति। श्रुतव्य, श्रोतव्य, तत्र त्रिषु लिङ्गेषु कर्मणि प्रयोगे श्रोतव्यः, श्रोतव्या, श्रोतव्यं। दु इति धातु तव्य, तव्य दोतव्यम् इति रूपं, तत्र दोतव्यः, दोतव्या, दोतव्यम् इति रूपं। सृ धातु, सृ धातोः तव्य प्रत्यये श्रोतव्यं, तत्र भावे अर्थे दत्तमस्ति। सु इति करं यत्र अकर्मकधातवः भवन्ति तेषां तु भावार्थे एव प्रयोगः भवति। वयं जानीमः अकर्मकेभ्यः धातुभ्यः तत्र भावार्थे एव भवति। सकर्मकेभ्यः धातुभ्यः तु किं भवति, तत्र कर्मणि अपि भवति इति। तेन कारणेन तत्र यत्र केवलं नपुंसकलिङ्गमेव दृश्यते, त्रिषु लिङ्गेषु न दृश्यते, तत्र अस्माभिः ज्ञातव्यम् अकर्मकः धातुः इति। तत्र श्रुतव्य, श्रोतव्य, सुतव्य, सोतव्य, सोतव्यः, सोतव्या, सोतव्यम् इति त्रिषु लिङ्गेषु रूपं भवति। यु धातु, यु धातोः अपि उकारान्तः, तत्र ओ भवति, तदनन्तरम् इडागमः भवति। तेन कारणेन तत्र पुनः किं भवति, तत्र यवितव्यम् इति रूपं भवति। यवितव्यः, यवितव्या, यवितव्यं, हुतव्य, होतव्य इति पूर्वमागतमस्ति। ऊकारान्त धातु भवति। ऊकारान्त धातु, ऊकारान्त धातोः अपि एवमेवं भवति। ऊकारस्य गुणः भवति, तदनन्तरम् इडागमः तत्र अस्ति, तर्हि इकारः अस्ति चेत् तत्र किं भवति, अवादेशः भवति। यदा पू धातु, तत्र इडागमः अस्ति, पू धातु भवति। पू धातु तव्य, तत्र ओकारः भवति, तत्र पो भवति, पो भवति, अनन्तरम् अवादेशः भवति, तर्हि पवितव्य इति रूपं भवति। भू धातु भवितव्य, शू धातु सवितव्य, षकारस्य सकारः भवति। सामान्यतः तत्र सकारादेशः भवति। तेन कारणेन शू इति धातु अस्ति चेदपि प्रयोगे तु तत्र सकारः दृश्येत, सवितव्य इति रूपं भवति। धू धातु तत्र धवितव्य इति प्रातिपदिकं भवति। तर्हि एवं तस्य यत्र सकर्मकधातवः भवन्ति तत्र त्रिषु लिङ्गेषु यदा पू पवितव्यः, पवितव्या, पवितव्यं, भूधातु भवितव्यं, तदनन्तरं सवितव्यः, सवितव्या, सवितव्यं, धवितव्यः, धवितव्या, धवितव्यम् इति त्रिषु लिङ्गेषु रूपं भवति। पश्यतु, अपरः कश्चन विषयः ऋकारान्तधातूनां। ऋकारान्तधातूनां विषये वयं पूर्वमेव दृष्टवन्तः। तत्रापि गुणः भवति, ऋकारान्तधातूनाम् अपि गुणः भवति, परन्तु तत्र गुणः भवति चेत् अकारः भवति ऋकारस्य स्थाने, परन्तु केवलम् अकारः न भवति। तत्र यदा ऋकारस्य यदि गुणः भवति, वयं जानीमः ऋकारस्य गुणः भवति चेत् तत्र किं भवति, रपरः सन्नेव प्रवर्तते इति वयं सन्धिप्रकरणे पठितवन्तः। उरण् रपरः इति सूत्रमस्ति। उरण् रपरः इति तत्र सूत्रमस्ति खलु। यदा ऋकारस्य स्थाने यः गुणः भवति सः
रपरः सन्नेव प्रवर्तते, तस्य रपरत्वं भवति। तद् वस्तुतः केवलं ऋकारस्य न, ऋकारस्यापि एवमेवं भवति। ऋवर्णयोर्मितः सावरण्यं वाच्यम् इति नियमः। ऋकारस्य यः नियमः सः ऋकारस्यापि भवति। किमर्थं? तत्र परस्परं सावरण्यम् अस्ति इति कारणेन सवर्णत्वम् अस्ति। तर्हि यदा ऋकारस्य गुणः भवति चेत् अर् इति भवति, अनन्तरं ऋकारस्य गुणः भवति चेत् अल् इति भवति। यदा ऋकारस्य वृद्धिः भवति चेत् आर् इति भवति, लुकारस्य वृद्धिः भवति चेत् आल् इति भवति। भवन्तः अनोटेशन्स् मध्ये कृपया किमपि न करोतु। अनोटेशन्स् मध्ये किमपि स्क्रीन् मध्ये करोति तद् मम स्लैड्स् मध्ये तस्य मार्किङ्ग्स् आगच्छति। कृपया भवन्तः कर्सर् पार्श्वे मौस् पार्श्वे स्थापयतु यदि कंप्यूटर् मध्ये उपयोगं कुर्वन्ति। अन्यथा फोन् यदि उपयोगं कुर्वन्ति भवन्तः तत् स्वीकृत्य फोन् कुत्रचित् स्थापयतु, तत् स्क्रीन् मध्ये पुनः किमपि न करोतु। अनन्तरम् एकं पुस्तकं स्वीकरोतु, एकं पेन् स्वीकरोतु, यद्यत् अहं वदामि तद् आवश्यकं लेखनं करोतु। कंप्यूटर् पुरतः उपविशामः, मोबैल् पुरतः उपविशामः इति बोधः न भवतु, वर्गे उपविशामः इति चिन्तनं भवतु। कृतव्य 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 इति भवति चेत् तत्र ऋकारस्य स्थाने अर् इति तत्र भवति। ऋकारस्य गुणः भवति। ऋकारस्य गुणः भवति चेत् किं भवति? अर् इति भवति। तर्हि कर् इति तव्य, कर्तव्य, कर्तव्य इति रूपं भवति। कर् प्लस् तव्य कर्तव्य, कर् अधिकं तव्य कर्तव्य इति रूपं भवति। तत्र पश्यतु, अन्यानि रूपाणि अपि सन्ति। तत्र वयं पश्यामः, तत्र एतस्य त्रिषु लिङ्गेषु रूपं भवति। तत् अहं पूर्वमेव उक्तवान्। तत्र कर्तव्यः इत्यपि रूपमस्ति, कर्तव्यौ इत्यपि रूपमस्ति, कर्तव्याः इत्यपि रूपमस्ति। तत्र अनन्तरं स्त्रीलिङ्गे अपि कर्तव्या, कर्तव्ये, कर्तव्याः, नपुंसकलिङ्गे कर्तव्यं, कर्तव्ये, कर्तव्यानि इति भवन्ति। तेन अन्यानि अन्ये केचन ऋकारान्त धातवः। तत्र उदाहरणाय तत्र पश्यतु, कृधातोः तव्यप्रत्ययः कर्तव्य इति प्रातिपदिकं। तस्य त्रिषु लिङ्गेषु कर्तव्यः, कर्तव्या, कर्तव्यं। स्मृधातोः तव्यप्रत्ययः स्मर्तव्य, स्मर्तव्यः, स्मर्तव्या, स्मर्तव्यम् इति रूपं। तदनन्तरं सृधातोः तव्यप्रत्यये सर्तव्य इति रूपं। बहूनि रूपाणि शब्दान् वयं कदाचित् प्रथमवारं शृणुमः। सर्तव्यः, सर्तव्या, सर्तव्यं, भर्तव्यः, भर्तव्या, भर्तव्यम् इति अस्ति। तत्र क्रियापदानाम् अध्ययनेन महान् लाभः कः इत्युक्ते बहूनां धातूनां परिचयः भवति। यदा अहम् एकं सामान्यं विवरणं करिष्यामि, सामान्यतः वाक्यनिर्माणसन्दर्भे यदा वयं वक्तुं प्रयत्नं कुर्मः संस्कृतेन अथवा लेखितुं प्रयत्नं कुर्मः, अस्माकम् अत्यधिका समस्या तु क्रियापदानां प्रयोगे भवति। क्रियापदानां प्रयोगे समस्या किमर्थम् इत्युक्ते प्रापर् कस्य क्रियायाः कृते कः शब्दः आवश्यकः, कः धातुः आवश्यकः इति विषये कदाचित् अस्माकं भ्रमः भवति। तेन कारणेन भुवादि कृदन्तप्रकरणस्य अभ्यासेन बहूनां सहस्राधिकधातूनाम् अत्र परिचयः भवति। तेन कारणेन लेखनकाले वा भाषणकाले वा अस्माकम् अधिकः लाभः भवति। तेन धातुपरिचयः अत्यधिकं। प्रापर् कस्मिन् समये कः धातुः प्रयोक्तव्यः इति विषये अस्माकम् एतेन ज्ञानं भवति। अस्तु, नाम भृधातु भर्तव्य इति रूपमुक्तं मया। तदनन्तरं पुनः ऋकारान्ताः अपि धातवः सन्ति। ऋकारान्ताः धातवः तत्र पश्यतु के धातवः इति सन्ति इति। तत्र तृधातोः तव्यप्रत्ययः, तृधातोः तव्यप्रत्यये सति तरितव्य इति रूपं भवति। तरितव्यः, तरितव्या, तरितव्यम् इति। प्र इति धातुः भवति। प्रधातोः परितव्य, परितव्या, परितव्यम् इति रूपं। कृ इति धातु तस्य तव्य, करितव्य इति अस्ति। करितव्य, करितव्या, करितव्य, कृ भिन्ना अस्ति, कृ भिन्ना अस्ति। गृ धातु तव्य प्रत्यये गरितव्य
इति अस्ति, गरितव्या इति अस्ति, गरितव्यम् इति अस्ति ऋकारान्तस्य। एचन्तानां धातूनां विशेषः मया ह्यः प्रतिपादितः। एचन्तानां धातूनां कथं भवति तत् अकारादेशः भवति इति उक्तम्। एचन्तानां ए ओ ऐ औ एचन्तः इति वयं जानीमः, ए ओ ऐ औ इति एतेषां। ह्वे इति धातु, ह्वे इति एकारस्य उदाहरणम्, एकारान्त धातोः उदाहरणम्। ए इत्यस्य तव्यप्रत्यये सति ह्वातव्य इति रूपं भवति, ह्वातव्य इति रूपं भवति। ह्वे इत्यस्य आकारादेशः भवति। तर्हि ह्वातव्यः, ह्वातव्या, ह्वातव्यम् इति रूपं भवति। दो इति धातु ओकारः भवति, ओकारान्त धातु, तत्र तव्यप्रत्यये सति दातव्य इति रूपं भवति। दातव्यः, दातव्या, दातव्यम् इति त्रिषु लिङ्गेषु। ऐकारान्तः धातु तत्र गै इति तत्र अस्ति, तव्य, गातव्य इति अस्ति, गातव्यः, गातव्या, गातव्यम् इति रूपं भवति। ध्यै इति ऐकारान्त धातु, ध्यै इति ध्यानार्थे तव्य, ध्यातव्य, ध्यातव्यः, ध्यातव्या, ध्यातव्यम् इति त्रिषु लिङ्गेषु रूपं भवति। अग्रिमः कश्चन प्रकारः अहं पूर्वम् उक्तवान्, अदुबध, अदुबध धातवः, अदुबधाः धातवः। उपधा, अलोन्त्यात् पूर्व उपधा इति तत्र नियमः। अलोन्त्यात् पूर्व उपधा इति अस्ति। अर्थात् तद् वयं जानीमः, अहं ह्यः अपि तत्र विवरणं कृतवान्। अन्तिमः वर्णः, अन्तिमवर्णधातोः अन्तिमः वर्णः, अन्तिमवर्णात् पूर्वं यः वर्णः यदि भवति तस्य उपधा इति संज्ञा। यदि तत्र अकारः ह्रस्वः अकारः भवति तर्हि सः धातुः अदुबधः धातुः। उदाहरणाय पच धातु, पच धातु अस्ति, पच धातु पश्यतु, अन्तिमः वर्णः चकारः, अन्तिमवर्णात् पूर्ववर्णः अकारः, पकारोत्तर अकारः, तर्हि अत्र ह्रस्वः अकारः, ह्रस्वः अकारः अस्ति इति कृत्वा अयं धातुः अदुबधः इति उच्यते। अदुबधः, अदुबधः इति पारिभाषिकः शब्दः। अग्रे बहुत्र अस्माकं प्रयोगः भवति एतस्य शब्दस्य। तत्र पश्यतु, तत्र कथमस्ति, पच इति अस्ति। पच इति भवति चेत् किं भवति, तत्र चकारस्य ककारादेशः भवति, कुत्वं भवति तत्र। पच इति तत्र पच प्लस् तव्य, पक्तव्य इति रूपं भवति। पच प्लस् इति तत्र पक्तव्य इति रूपं भवति। तर्हि पक्तव्य विशेषरूपाणि भवन्ति एतानि। वच इति भवति चेत् तत्र वक्तव्य इति रूपं भवति। वक्तव्यः, वक्तव्या, वक्तव्यम्। पदधातु अस्ति, अतुपद अस्ति, परन्तु तत्र कश्चन नियमः भिन्नः, तत्र पतितव्यम् इति भवति। पठधातु भवति, पश्यतु तत्र पठधातु भवति चेत् तत्र इडागमः भवति, तत्र पतितव्यः, पतितव्या, पतितव्यम् इति रूपं भवति। इदुपधाः धातवः, इदुपधाः धातवः कथं भवन्ति इति भवन्तः पश्यन्तु। यदा यदा उपधास्तस्य इकारस्य गुणः भवति, एकारः भवति इति अस्ति। यदा इदुपधा इति, इदुपधा इति पुनः विवरणस्य आवश्यकता नास्ति। उपधायां ह्रस्वः इकारः भवति। यदा वयं जानीमः, यदा अत्, इत् इत्यादिकं वयं वदामः, इत् इति अत्रत्य इत् भिन्नमस्ति। यदा हलन्त्यमिति सूत्रेण यद् इत् भवति तद् भिन्नमस्ति। तत्र इत् इत्युक्ते तस्य सा एका संज्ञा अस्ति, सा संज्ञा तत्र एति गच्छति इत्यर्थे इत् इति तत्र संज्ञा भवति, तस्य लोपः भवति। अत्र तथा नास्ति। अत्र वर्णानां ह्रस्वदीर्घ प्लुतादिकं दर्शयितुं तपरकरणमस्ति। अत्र इत्, अत् इत्यत्र तपरकरणमस्ति। तपरस्तत्कालस्य इति सूत्रं स्मरतु भवन्तः। तपरस्तत्कालस्य इति सूत्रमस्ति, यत्र तः परे वा तस्तात् परे वा भवति तत्र समकालस्यैव संज्ञा भवति इति नियमः अस्ति। तत्र किं भवति, तः इति योजयति, केनापि ह्रस्वस्वरेण सह तवर्णं योजयति, तर्हि यदा ह्रस्ववर्णेन सह तस्य ह्रस्वं गृह्णाति। एतस्मिन् विषये भवन्तः मम अपरः वर्गः भवति, तदहम् अनन्तरं सूचयिष्यामि।
तत्र भवन्तः भागं स्वीकुर्वन्ति तर्हि स्वराणां व्यञ्जनानां मायाप्रपञ्चः कः, तत्र कथं सन्ति विषयः भवति इति मम अपरः कश्चन साप्ताहिकवर्गः प्रचलति। भवन्तः न तस्मिन् श्रूयते विषये वा? अहं सूचयिष्यामि। भवन्तः तत्र भागं स्वीकर्तुं शक्नुवन्ति। तर्हि अत् इत्युक्ते ह्रस्वः अकारः इत्यर्थः, इत् इत्युक्ते ह्रस्वः इकारः इत्यर्थः। तत्र लिख इति अत्र इदुपधा अस्ति, ह्रस्वः इकारः उपधायाम् अस्ति, तेन लिखतव्य लेखितव्य इति प्रातिपदिकं। तस्य त्रिषु लिङ्गेषु रूपं भवति लेखितव्यः, लेखितव्या, लेखितव्यम् इति। अनन्तरं मिलधातु, मिलधातोः अपि एवमेवम् अस्ति, तत्रापि त्रिषु लिङ्गेषु रूपं भवति। तत्र क्षम्यताम्, तत्र अकर्मकधातु एकस्मिन्नेव भावार्थे मेलितव्यं। तदनन्तरं पश्यतु भित् धातु, सर्वे धातवः अत्र इतुपधाः धातवः। भित् धातु तव्य, भेतव्य, भेतव्यः, भेतव्या, भेतव्यम् इति अस्ति। छित् धातु, छित् धातोः तत्र तव्य प्रत्यये कथं भवति, चेतव्यः, चेतव्या, चेतव्यम् इति प्रयोगः भवति। तदनन्तरम् अग्रिमा धातु अस्ति क्षिप् धातु। क्षिप् धातोः प्रयोगे कथं भवति, तत्र क्षेप्तव्य इति रूपं भवति। क्षेप्तव्यः, क्षेप्तव्या, क्षेप्तव्यम् इति तत्र त्रिषु लिङ्गेषु रूपं भवति। पश्यतु अग्रिमम् उदुबधा इति अस्ति। उदुबधा, उदुबधा इत्युक्ते इदानीं स्पष्टम्, उकारः, ह्रस्वः उकारः, ह्रस्वः उकारः उपधायाम् अस्ति चेत् उदुबधा इति उच्यते। उदुबध धातवः उदुबधा इत्युच्यते। तर्हि तत्र किं भवति, उदुबधा इत्यत्रापि गुणः भवति। गुणः भवति चेत् किं भवति, ओकारः भवति। गुणः भवति, ओकारः भवति। ओकारः भवति चेत् कथं रूपं भवति इति वयं पश्यामः। तत्र मुच धातु, मुच धातोः, मुच धातु तत्र उदाहरणाय मुच धातोः उकारः, चकारात् पूर्वतन उकारः, चकारात् पूर्वतनः उकारः, तत्र उकारः उपधा ह्रस्वः अस्ति। तर्हि मुच इति मुच धातु तव्य मोक्तव्य इति भवति, कुत्वं भवति। यत्र चकारः भवति तत्र कुत्वं भवति, चवर्गः भवति तत्र कुत्वं भवति। कुत्वम् इत्युक्ते कवर्गादेशः भवति। कुत्वं भवति इत्युक्ते मम कथनस्य आशयः कवर्गादेशः भवति इत्यर्थः। तत्र मुच तव्य कथं रूपं भवति, मोक्तव्य इति रूपं भवति। मोक्तव्यः, मोक्तव्या, मोक्तव्यम् इति भवति। भुज धातु, भुज धातु अपि एवमेव अस्ति। भुज धातोः अपि एवं प्रयोगः, तत्र ओकारः, तर्हि भोक्तव्यः, भोक्तव्या, भोक्तव्यम् इति रूपं भवति। नुत धातु, नुत धातोः तव्य प्रत्यये नोत्तव्य इति तत्र प्रातिपदिकं। नोत्तव्यः, नोत्तव्या, नोत्तव्यम् इति रूपं भवति। युज धातु, युज धातोः तव्य प्रत्यये तत् किं भवति, योक्तव्य इति शब्दः भवति, प्रातिपदिकं भवति। योक्तव्यः, योक्तव्या, योक्तव्यम् इति अस्ति। क्रुध धातु, क्रुध धातोः तव्य प्रत्यये तत्र किञ्चित् भिन्नं भवति। तत्र नियमः भवति, नियमपठनम् अनन्तरं क्रोद्धव्य इति भवति। क्रोद्धव्यः, क्रोद्धव्या, क्रोद्धव्यम् इति त्रिषु लिङ्गेषु तस्य रूपं भवति। यदा उदुपध धातूनां विषये एवं नियमः भवति। इतोपि सन्ति तत्र ऋतुपधः इति। ऋतुपधाः धातवः, अर्थात् यस्य धातोः उपधायां ऋवर्णः भवति, तेषां भिन्ननियमः भवति। यदा तत्र उपधस्तस्य ऋकारस्य गुणः भवति, उपधा मध्ये यः ऋकारः भवति तस्य ऋकारस्य गुणः भवति। एतेन किं भवति, भवन्तः हस्ते एकः धातुः भवति, तर्हि तत्र प्रत्ययः भवति चेत्, अहं केवलं तव्यप्रत्ययं स्वीकृत्य वदन् अस्मि। इदानीं भिन्नभिन्नप्रत्ययाः भवन्ति। अहं पूर्वमेव उक्तवान्, अस्माभिः 140 पर्यन्तं प्रत्ययानां प्रयोगः पठनीयः।
अस्माकं टार्गेट मासत्रयं वा मासचतुष्टयम् अस्माकं लक्ष्यमस्ति 140 पर्यन्तं 130 to 140 पर्यन्तं प्रत्ययानां सर्वधातुभिः सह कथं प्रयोगः भवति इति अध्ययनम्। अहं केवलम् एक धातुं स्वीकृत्य अहं वदन् अस्मि इदानीम्। अनन्तरं तद् सर्वेभ्यः धातुभ्यः यः प्रत्ययः भवति, सर्वे प्रत्ययाः सर्वेभ्यः धातुभ्यः न भवति, कुत्रचित् नियमः अस्ति। अस्तु, उपदास्तस्य ऋकारस्य गुणः भवति, तर्हि तत्र अरु इति भवति। यदा वृध इति धातु, वृध धातोः कथं भवति, धकारः धकारः अन्तिमवर्णः, तस्य पूर्वतरवर्णः ऋकारः, ह्रस्वः, तत्र उपदास्तस्य ऋकारस्य गुणः, तर्हि वृ इति वर इति भवति, ऋकारस्य अरि, तर्हि वर इति भवति। तर्हि तत्र वर्धितव्य इति प्रातिपदिकं भवति, वर्धितव्यम् इति रूपं भवति तत्र अकर्मकधातु। वृद्धधातु ऋकारोपधः ऋतुपथः वर्तितव्यम् इति अस्ति, वर्तितव्यम् इति। नृतधातु तव्यप्रत्ययः नर्तितव्य इति प्रातिपदिकं भवति, नर्तितव्य। अनन्तरं नर्तितव्यम् इति तस्य प्रयोगः। हर्ष इति धातु, हर्षधातोः कथं भवति रूपं, तव्य हर्षितव्य इति, हर्षितव्यम् इति रूपं भवति, हर्षितव्यम्। वृषधातोः वर्षितव्य इति भवति, वर्षितव्यः, वर्षितव्या, वर्षितव्यम् इति तत्र त्रिषु लिङ्गेषु रूपं भवति। केवलं भवतां किञ्चित् प्रयोगम् इदानीम् अग्रिमप्रयोगः, यदा तव्यप्रत्ययस्य अहम् इतोपि द्वित्रि प्रत्ययानां परिचयं कारयामि, तदनन्तरं वयं साक्षात् सिद्धान्तकौमुदीतः वयं पठितुं प्रयत्नं कुर्मः। कृत्यप्रकरणं यदा समाप्तं भवति, कृत्यप्रकरणस्य समाप्तेः अनन्तरं वयं पूर्वकृदन्तप्रकरणं गच्छामः। तर्हि पूर्वकृदन्तप्रकरणस्य धातूनां किञ्चित् अत्रैव परिचयं कारयामि। इदानीं भवन्तः पश्यन्तु, भवतां पुरतः कानिचन वाक्यानि सन्ति। तेषु वाक्येषु वर्णभेदः यत्र दृश्यते तत्र प्रत्ययभेदः। इदानीं पर्यन्तं वयं तत्र तव्यत् इति वयं पठितवन्तः। इदानीं तत् प्रकरणं समाप्तं तत्र। इदानीं पश्यतु, उपासनीयं यत्नेन शास्त्रं व्याकरणं महत्, प्रतीपभूतं सर्वासां विद्यानां यत् अवस्थितम् इति तत्र एकः श्लोकः। श्लोकस्य अर्थः तु स्पष्टः। यदा यत्नेन व्याकरणं शास्त्रं महत् उपासनीयं, व्याकरण अध्ययनं नाम तत् सरलं कार्यं नास्ति, तदर्थं महत् कष्टम् अनुभोक्तव्यं भवति, तदर्थं महान् श्रमः करणीयः भवति, सरलतया अधिगन्तुं न शक्यते। परन्तु एकवारं तद् भवति, प्रदीपभूतं सर्वासां विद्यानां यदवस्थितम् इति अस्ति। यदि एकवारं व्याकरणम् अधिगतं भवति तर्हि तद् अन्येषां सर्वेषां शास्त्राणाम् अध्ययनाय, अन्यविषयाणाम् अध्ययनाय प्रदीपभूतं भवति इति एकः विषयः। तत्र श्लोकविवरणम् इति मम उद्देशः अधिकं नास्ति। तत्र प्रयोगः अस्ति उपासनीयम् इति प्रयोगः। अयं प्रयोगः कृत्प्रयोगः, कृदन्तशब्दः, तत्र अनीयर् प्रत्ययान्तः शब्दः, अनीयर् इति प्रत्ययः। एते सर्वे अनीयर् इति प्रत्ययान्तः शब्दाः। तत्र पश्यतु, मनसा सततं स्मरणीयं, वचसा सततं वदनीयं, लोकहितं मम करणीयं, एते सर्वे स्मरणीयं, वदनीयं, करणीयं, दुःखसागरे तरणीयं, न च निज भवने रमणीयम्, अहर्निशं जागरणीयम् इत्यत्र सर्वत्र पश्यतु समानं रूपं। स्मरणीय, उपासनीयं, स्मरणीयं, करणीयं, तरणीयं, रमणीयं, जागरणीयम्, एतानि सर्वाणि रूपाणि समानानि। एतानि सर्वाणि रूपाणि अनीयर् इति कृत्प्रत्ययान्ताः शब्दाः। प्रत्ययः अनीयर् प्रत्ययः। अनीयर् प्रत्ययः तव्यतव्यानीयर् इति एकमेव सूत्रं तत्र अस्ति अग्रे।
तव्य तव्यत् अनियर् इति एकेनैव सूत्रेण प्रत्ययत्रयं विधीयते तव्यत् अनन्तरं तव्य अनन्तरम् अनियर् इति तत्र अनियर् प्रत्ययस्य वैशिष्ट्यं नाम किं किम् अस्ति इति वयं पश्यामः अनियर् प्रत्ययस्य अपि तत्र एवमस्ति एवं विशिष्ट धातुभ्यः भवति इति नास्ति अनियर् प्रत्ययः अपि सर्वेभ्यः धातुभ्यः भवति अयम् आर्धधातुकः प्रत्ययः अस्ति अयम् आर्धधातुक प्रत्ययः अस्ति किमर्थम् अनीय इति अस्ति खलु तिङ्क्षित् सार्वधातुकं वयं जानीमः तिङ्क्षित् सार्वधातुकं तदितर आर्धधातुकम् इति तर्हि अत्र अनीयर् अस्ति तत् तिङ् अपि नास्ति षित् अपि नास्ति तेन कारणेन आर्धधातुकसंज्ञः भवति आर्धधातुकप्रत्यये परे यानि गुणादिकार्याणि उच्यन्ते तानि सर्वाणि धातोः भवन्ति पूर्वमुक्तं गुणादिकार्याणि वयं यथा पूर्वं पठितवन्तः ते सर्वे नियमाः अत्रापि भवन्ति अनीयर् प्रत्ययस्य इडागमस्तु न भवति अनीयर् प्रत्ययः यत्र भवति तत्र तु इडागमः न भवति स्वरः अस्ति खलु स्वरादि अस्ति इति कृत्वा तत्र न भवति यदि वलादि प्रत्ययः भवति व्यञ्जनानि भवन्ति चेदेव इडागमः भवति आर्धधातुकस्य इड्वलादेः इति सूत्रमस्ति पठामः वयम् अग्रे आर्धधातुकस्य इड्वलादेः इति अस्ति तत्र यत्र अनीयर् प्रत्ययः स्वरादि अस्ति अजादि अस्ति इति कृत्वा तत्र इडागम विषयः तु न भवति रेफस्य इत्संज्ञा भवति अनीयर् इत्यत्र अनीयर् इति प्रत्ययः तत्र यः रेफः दृश्यते रवर्णः तस्य तु इत्संज्ञा भवति लोपः भवति इत्संज्ञा लोपः भवति इत्संज्ञा लोपः भवति चेत् अवशिष्यते अनीय इति अवशिष्यते अनीय इति अवशिष्यते तत्र पुनः उक्तम् अनीयर् प्रत्ययान्तस्य त्रिषु लिङ्गेषु प्रयोगः भवति अनीयर् प्रत्ययान्तस्य तु त्रिषु लिङ्गेषु तत्र प्रयोगः भवति इति तदपि उक्तं तदनन्तरं वयम् अग्रे सामान्यनियमाः तव्यविषये यथा वयं दृष्टवन्तः एवम् अनीयर् विषये अपि केचन नियमाः सन्ति तान् दृष्ट्वा अग्रे पश्यामः तत्र कथं कथं कुत्र भवति सकर्मकेभ्यः धातुभ्यः कर्मार्थे अनीयर् प्रत्ययः भवति सकर्मकेभ्यः धातुभ्यः कर्मार्थे अनीयर् प्रत्ययः भवति तदनन्तरम् अकर्मकेभ्यः धातुभ्यः भावार्थे अनीयर् प्रत्ययः भवति तदनन्तरं कर्मार्थे विद्यमानस्य अनीयर् प्रत्ययान्तस्य त्रिषु लिङ्गेषु प्रयोगः भवति वयं जानीमः कर्मणि प्रयोगे तु त्रिषु लिङ्गेषु प्रयोगः भवति भावार्थे विद्यमानस्य अनीयर् प्रत्ययान्तस्य नपुंसकलिङ्गे एव प्रयोगः भवति कारण भावार्थे तु नपुंसकलिङ्गे एव तत्र प्रयोगः भवति इति अस्ति अयं विषयः सरलः यदा एवं वयं तव्यविषये यदा वयं दृष्टवन्तः तदेव अत्रापि अनुवर्तते तत्र विशेषतया तत्र वक्तव्यं नास्ति उदाहरणानि वयं पश्यामः तेषां किञ्चित् परिचयः भवति अस्मभ्यम् उदाहरणेभ्यः तत्र किं किम् अस्ति इति एकवारं पश्यामः एकनिमेषः पश्यतु भवन्तः तत्र निरञ्जन तत्र एक अनोटेशन् दृश्यते तन्मध्ये तद् निष्कासयितुं शक्नोति चेत् निष्कासयतु अन्यथा अग्रे तद् तत् क्रोस् कृतमिव दृश्यते अस्तु पाधातोः तत्र किमस्ति पाधातोः आकारान्तधातवः आकारान्तधातुभ्यः यदा अनीयर् प्रत्ययः क्रियते तर्हि कथं रूपं भवति इति पश्यामः पा धातु पा अनीय पानीय इति भवति पानीयः पानीया पानीयम् इति नपुंसकलिङ्गे यदि त्रिषु लिङ्गेषु रूपं भवति दा धातोः अनीय प्रत्यये दानीय इति शब्दः भवति दानीयः दानीया दानीयम् इति भवति
एतस्य अनीयर प्रत्ययस्य प्रयोगं तु वयं जानीमः कारणं तद् आदौ अहम् उक्तवान् प्रैष अतिसर्ग इत्यादि अहम् उक्तवान् तद् भवन्तः एकवारं स्मरन्तु ह्यः मया तत् सर्वं प्रतिपादितमस्ति धा धातोः अनीय प्रत्यये स्थानीयः धानीया धानीयम् इति रूपं भवति तदनन्तरं हा धातोः प्रयोगे किं भवति हा धातुः भवति चेत् तत्र हा धातोः हानीयः हानीया हानीयं ज्ञाधातोः ज्ञानीयः ज्ञानीया ज्ञानीयम् इति रूपं भवति स्नाधातोः अनीय स्नानीयं तत्र स्नानीयम् इति तत्र अकर्मक धातु अस्ति इति कृत्वा तत्र अन्यलिङ्गेषु प्रयोगः नास्ति स्नानीयं चूर्णम् इत्यादि प्रयोगः भवति स्नानीयं चूर्णम् इत्यादि प्रयोगः तत्र अस्ति स्थाधातु स्थानीयं तत्र पश्यतु रेफः ऋकारः षकारः इति त्रयः वर्णाः निमित्तम् इति उच्यन्ते तत्र यदा यदा निमित्तम् इति वदति तत्र रेफः भवति ऋकारः भवति ऋकारः भवति यदा एतेभ्यः निमित्तेभ्यः परं यदि नकारः भवति तस्य नकारः करणीयः इति नियमः तत्र निमित्तमस्ति किं निमित्तमस्ति रेफः ऋकारः षकारः कस्य कृते निमित्तमस्ति नकारः भवति तत्र यदा नकारः भवति एतस्यात् पूर्वम् एतदनन्तरं तर्हि किं रेफात् परं ऋकारात् परं षकारात् परं यदि तत्र नकारः भवति तस्य नकारस्य किं भवति तत्र णकारः भवति तत्र तत्र तदर्थं निमित्तमस्ति रेफः ऋकारः षकारः इति निमित्तं भवति यदा निमित्तात् परः यदा नकारः भवति तस्य णकारः करणीयः इति अस्ति नकारः करणीयः तत्र तदर्थं भिन्नभिन्नानि सूत्राणि नत्वविधि इति अस्ति नत्वप्रकरणम् इति भवति नत्वप्रकरणम् इति तत्र भवति सामान्यतः अष्टाध्यायी तत्र एवमस्ति भिन्नभिन्नसन्दर्भेषु नकारस्य नत्वं भवति इति बहूनि सूत्राणि तत्र सन्ति तत्र रसाभ्यां नोणः समानपदे अट्कुप्वाङ्नं व्यवायस्य इत्यादि इत्यादि सूत्राणि भवन्ति कुत्रचित् नकारस्य निषेधः अपि भवति यदा पदान्तस्य न इत्यादि यदा कुत्रचित् यदा एतत् निमित्तम् अस्ति चेदपि नकारस्य नत्वं न भवति तदपि अस्ति अर्थात् नत्वविधिरपि अस्ति कुत्रचित् नत्वनिषेधः अपि अस्ति सन्दर्भानुसारं समयानुसारं तस्य वयम् अध्ययनं कुर्मः यदा यदा धातवः भवन्ति प्रत्ययाः भवन्ति तत्र वयं पश्यामः इदानीं निमित्तमात्रं तत्र किञ्चित् उपलक्षणरूपेण केचन धातवः अत्र भवन्ति यदा उदाहरणाय तीर इति भवति तीरतः न भवति चेत् तीर्ण इति भवति तीरतः न भवति चेत् तीर्ण इति उदाहरणं भवति पश्यतु तत्र नकारात् पूर्वं रेफः अस्ति इति कृत्वा तीर्ण इति रूपं भवति पुष इति शब्दः पुष इति धातु तस्मात् नाति इति भवति इति चिन्तयतु तर्हि पुष नाति इति स्थिते तत्र किं भवति नकारस्य नकारः भवति किमर्थं तत्र षकारः पूर्वमस्ति इति कृत्वा अहम् उक्तवान् रसाभ्यां नोण इति पुनः मातृ इति ऋकारस्य उदाहरणं पश्यतु ऋकारस्य एवमस्ति मातृ नाम इति अस्ति नाम इति तत्र षष्ठी बहुवचनस्य प्रत्ययः अस्ति आम तस्य पुनः नुडागमः तर्हि मातृ नाम इति अस्ति मातृ नाम इति स्थिते तत्र नकारस्य किं भवति ऋकारः अस्ति पूर्वं ऋकारः पूर्वमस्ति इति कृत्वा तत्र नकारस्य स्थाने णकारादेशः भवति निमित्तस्य नकारस्य च मध्ये यदि एते वर्णाः भवन्ति तर्हि अपि नकारस्य नकारः करणीयः के वर्णाः यदा द्वयोः मध्ये व्यवधानं भवति चेत् द्वयोः मध्ये व्यवधानं भवति चेत् कयोः द्वयोः निमित्त अनन्तरं नकार एतयोः द्वयोः मध्ये यदि व्यवधानमस्ति अन्येषां वर्णानां व्यवधानम् अथवा अन्यैः वर्णैः व्यवधानं भवति तत्रापि नकारः भवति परन्तु तत्र नियमः तत्र नियमितवर्णाः भवन्ति तेषां यदि व्यवधानं भवति तथैव तत्र नकारस्य नकारः भवति सर्वेषां वर्णानां
व्यवधाने सति तथा न भवति। तत्र के वर्णाः भवन्ति व्यवधाने? यदि स्वरैः व्यवधानं भवति तत्र नकारः भवति। स्वराः पुनः किमस्ति? ह य ह य व र एते वर्णाः यदि मध्ये भवन्ति अर्थात् निमित्तं तदनन्तरं पुनः नकारः, एतयोः मध्ये यदि हकारः ह य व र एते वर्णाः भवन्ति तथापि तत्र नकारस्य नकारः भवति। कवर्गस्थानि व्यञ्जनानि, कवर्गः यदि कवर्गवर्णाः भवन्ति चेदपि तत्र णत्वं भवति। पवर्गस्थानि, पवर्गः भवति चेदपि मध्ये पवर्गस्य वर्णाः भवन्ति चेदपि तत्र किं भवति? तत्र णत्वं भवति। तत्र अट्कुप्पाङ्गनं व्यवायेपि इति एकं सूत्रमस्ति, तत् केचन भवन्तः जानन्ति। तत्र अचन्तपुल्लिङ्गप्रकरणे इदं सूत्रं कौमुद्यां दृश्यते। तत्र केवलं किञ्चित् णत्व अभ्यासः अत्र करणीयः। तत्र क्षयनीय इति प्रातिपदिकं भवति, तर्हि तत्र पश्यतु, तत्र क्ष इत्यस्य स्थाने तत्र नकारः भवति, क्षयणीयम् इति भवति। तत्र एवम् अन्यानि उदाहरणानि सन्ति, करणीय, श्रवणीय, वर्धनीय, मर्दनीय, तर्पणीय, गर्हणीय इत्यादि तत्र उदाहरणानि भवन्ति। समयानुसारं वयं पश्यामः। इकारान्ताः धातवः, इकारान्त धातुभ्यः परे यदि अनीयर प्रत्ययः भवति तर्हि कथं रूपसिद्धिः भवति इति वयं पश्यामः। इकारस्य गुणः, इकारः, एकारस्य अचिपरे अय इति आदेशः, पूर्ववत् यदा वयं पूर्वं दृष्टवन्तः तदेव, अर्थात् तव्यप्रत्ययविषये वयं यथा कृतवन्तः तथैव अत्रापि करणीयम्। जी धातु, जी धातोः अनीयर जे इति भवति गुणः जे, तदनन्तरम् अय आदेशः जय अनीय जयनीय इति रूपं भवति। पश्यतु, तत्र जी इति मूलधातु इकारान्तः, इकारान्तधातोः गुणः जे भवति, जे अनीय, अनन्तरं तत्र जे इत्यत्र एकारस्य एचोयवायावः इति सूत्रं, तेन सूत्रेण अय इति आदेशः जय अनीय जयनीय इति भवति। तत्र एवमस्ति, पुल्लिङ्गे जयनीयः जयनीयौ जयनीयाः, स्त्रीलिङ्गे जयनीया जयनीये जयनीयाः, नपुंसकलिङ्गे जयनीयं जयनीये जयनीयानि इति रूपाणि भवन्ति। कानिचन रूपाणि तत्र प्रयोगार्थं तत्र अभ्यासाय, धातु जी जयनीय, धातु श्री श्रयणीय, श्रयणीय श्रयणीयः, तत्र किञ्चित् मुद्रणदोषः, श्रयणीयः श्रयणीया श्रयणीयम् इति अस्ति, तत्र किञ्चित् वर्णः लुप्तः। तत्र तदनन्तरं पुनः किमस्ति, तत्र श्रयणीय इति शब्दः दृष्टः, तदनन्तरं क्षी धातु क्षयणीयम् इति भवति। तत्र श्रयणीय इति भवति श्रयणीयं, क्षि आनीय क्षयणीय क्षयणीयं, तदनन्तरं स्नि अयनीय स्मयनीयं, तदनन्तरं श्वी अनीय श्वयनीय श्वयनीयम् इत्यादि रूपाणि भवन्ति। ईकारान्तधातवः, ईकारान्ताः धातवः, ईकारस्य कथं रूपाणि भवन्ति? ईकारस्यापि गुणः भवति, तत्र एकारस्य अचिपरे अय आदेशः भवति, पूर्ववदस्ति, तत्र अधिकविवरणं करणीयं नास्ति। इकारस्य यदा भवति, यदा नि अनीय ए अय नयनीय, ई अनीय अयनीय, क्री अनीय क्रयणीय, यत्र अकर्मकधातवः भवन्ति चेत् डी अनीय डयनीय, भी अनीय भयनीय, शी अनीय शयनीय इति रूपाणि भवन्ति। अन्य तत्र अपरस्मिन् पार्श्वे तत्र त्रिषु लिङ्गेषु रूपाणि दत्तानि सन्ति। इदानीं भवन्तः जानन्ति, तद् इदानीं वक्तव्यं नास्ति।
धातूनां विषयेपि यत्र पूर्वं तत्र एकारः आसीत् तत्र ओकारः भवति गुणः अव इति आदेशः भवति अवादेशः भवति तर्हि उकारस्य गुणः अनन्तरं तत्र ओकारस्य परे अचि परे अव इति आदेशः हु इति धातु हु धातोः अनीय इति प्रत्ययः हु धातोः अनीय गुणः भवति चेत् ओ ह इति अवादेशः भवति चेत् हवनीय इति रूपं भवति हवनीय पुल्लिङ्गे स्त्रीलिङ्गे नपुंसकलिङ्गे तत्र रूपं दत्तमस्ति परिचयार्थं कथं भवति इति पश्यामः तत्र श्रु इति धातु अनीय श्रवणीय इति रूपं भवति ओकारः तदनन्तरम् अवादेशः अवादेशः भवति तर्हि श्रवणीय इति रूपं भवति श्रवणीया श्रवणीयं तदनन्तरं दु धातु दु धातोः अनीय दवनीय इति शब्दः सृ धातोः अनीय श्रवणीय इति भवति श्रवणीयं सु धातु अनीय सवनीय सवनीयः सवनीय सवनीयम् इति रूपमस्ति यु धातु अनीय अनीय यवनीय यवनीयः यवनीया यवनीयम् इति अस्ति हु अनीय हवनीय हवनीयः हवनीया हवनीयम् इति अस्ति ऊकारान्तः धातवः समानं भेदः नास्ति केवलं धातु परिचयार्थं दत्तं पू धातु पवनीय भू धातु भवनीय सु धातु सवनीय भू इति धातु धवनीय इति रूपाणि भवन्ति ऋकारान्ताः धातवः तत्र एवमस्ति गुणः भवति चेत् अर् इति भवति प्रसिद्धरूपमस्ति कृ धातु अनीय कर इति भवति करणीय नकारस्य णत्वं करणीय रेफात् परमस्ति खलु नकारः करणीय इति करणीयः करणीयौ करणीयाः करणीया करणीये करणीयाः करणीयं करणीये करणीयानि इति रूपाणि अहं किञ्चित् धावन् अस्मि कारणम् एते विषयाः इदानीं भवन्तः जानन्ति इति कृत्वा ऋकारान्ताः धातवः ऋकारस्य गुणः अर् भवति तत्र किं भवति कृ तथा भवति न कृ करणीय स्मृ स्मरणीय सृ सरणीय भृ भरणीय इति रूपं भवति ऋकारान्ताः धातवः ऋकारस्य ऋकारान्तः गुणः भवति तृ इति तरणीय प्र इति परणीय कृ इति करणीय करणीय इत्येव भवति तत्रापि गृ इति गरणीय इति भवति एजन्ताः धातवः ह्वे तत्र एजन्तानां धातूनां तत्र किञ्चित् वैशिष्ट्यमस्ति भवन्तः जानन्ति आकारादेशः भवति ह्वे ह्वानीय दो ओकारान्त दो दानीय गै गानीय ध्यै ध्यानीय इति रूपाणि भवन्ति अन्य त्रिषु लिङ्गेषु रूपाणि भवन्ति अदुपथाः विवरणस्य आवश्यकता नास्ति पच अनीय पचनीय वच अनीय वचनीय पत अनीय पतनीय पठ अनीय पठनीय इदुपथ लिख इदुपथ इकारः उपधायामस्ति लिख लेख अनीय लेखनीय तत्र कानिचन रूपाणि लिख अनीय लेखनीय मिल अनीय मेलनीय भित अनीय भेदनीय छिद अनीय छेदनीय अनन्तरं किमस्ति क्षिप अनीय क्षेपणीय इति रूपाणि भवन्ति तत्र णत्वं भवति कारणं षकारः अस्ति पूर्वमिति कृत्वा उदुपथ मुच धातोः अनीय मोच अनीय मोचनीय मुचतव्य क्षम्यताम् अत्र वस्तुतः किञ्चित् तत्र दोषः जातः एवं करणीयम् अन्यत्रापि भवन्तः तत्र मम अनवधानेन तत्र किञ्चित् दोषः जातः अस्तु नाम
भुज धातु मुच धातु तत्र किं भवति मोचनीय इति भवति अन्यत्र सर्वत्र तथा रूपं द्रष्टव्यमस्ति अस्तु अहम् इदानीं युज युज अनीय योजनीय क्रुध अनीय क्रोधनीय इति भवति ऋतुपथ धातु तत्र वर्षणीय इति वृष धातु वर्षणीय इति तत्र वर्ष अनीय वर्षणीय इत्यादि कानिचन उदाहरणानि वृथ अनीय वृधनीय वर्धनीय वृत अनीय वर्तनीय नृत नर्तनीय हृष हर्षणीय तदनन्तरं वृष वर्षणीय इतोपि एक इदानीम् अन्यर् इति प्रत्ययस्य तत्र समाप्तमस्ति इदानीम् अत्र एकः श्लोकः अस्ति तं श्लोकं भवन्तः एकवारं पश्यन्तु गेयं गीता नाम सहस्रं ध्येयं श्रीपति रूपमजस्रम् नेयं सज्जन संगे चित्तं देयं दीन जनाय च वित्तम् इति अस्ति गेयं गीता नाम सहस्रं गेयं गातव्यम् इत्यर्थः पठनीय श्रीपति रूपम अजस्रं ध्येयं वारं वारं सज्जन संगे चित्तं नेयं दीन जनाय च वित्तं देयम् इति अस्ति अस्माकं तत्र चत्वारः शब्दाः द्रष्टव्याः गेयं ध्येयं नेयं देयम् इति चत्वारः शब्दाः एते शब्दाः तत्र यत् प्रत्ययान्ताः शब्दाः अन्येपि प्रत्ययः भवति यकारः भवति तत्र अन्येपि प्रत्ययः भवति चेदपि एवं भवति तत्र पश्यतु इतोपि एकः श्लोकः हेयं हर्म्यमितं निकुञ्ज भवनं श्रेयं प्रतेयं धनं पेयं तीर्थपयो हरेर्भगवतो गेयं पदाम्भोरुहम् नेयं जन्म चिराय दर्भशयने धर्मे निधेयं मनः स्थेयं तत्र सितासितस्य सविधे ध्येयं पुराणं महः इति श्लोकः तत्र पश्यतु के शब्दाः हेयं श्रेयं प्रदेयं पेयं गेयं नेयं निधेयं स्थेयं ध्येयम् एते सर्वे शब्दाः तत्र यकारः भवति यत् प्रत्ययः इति अत्र विषयः तर्हि तव्य तव्यत् यत् इति प्रत्ययः एते सर्वे कृत्यप्रत्ययाः प्रायः अचन्तेभ्यः धातुभ्यः यत् प्रत्ययः भवति पवर्गान्ताः अतुपथाः ये धातवः तेभ्यो भी भवति अयम् आर्धधातुकप्रत्ययः भवति अस्ति आर्धधातुकप्रत्यये परे यानि गुणादिकार्याणि उच्यन्ते तानि सर्वाणि धातोः भवन्ति यत् प्रत्ययस्य इडागमस्तु न भवति यत् प्रत्ययस्य तकारस्य इत्संज्ञा भवति प्रयोगे य इत्येव श्रूयते अर्थात् तकारः तत्र इत्संज्ञकः तस्य लोपः भवति इत्यर्थः यदि आकारान्त धातूनां यति प्रवासः कथं भवति आकारान्त धातुः भवति चेत् तत्र आकारस्य पुनः ईकारः भवति ईकारः भूत्वा तदनन्तरं पुनः एकारादेशः भवति एवं गतिः भवति केन केन सूत्रेण भवति इति तत् कौमुद्याः विषयः एवं प्रवासः अस्ति आ धातुः भवति पुनः ई भवति पुनः ए भवति पा पी अनन्तरं पे इति भवति प्रवासः यदा पश्यतु तत्र पा यत् इति भवति तदनन्तरं पी यत् इति भवति तत्र इकारादेशः भवति तदनन्तरं पुनः पे इति तत्र गुणः भवति एवं पेय पेय इति रूपं भवति यदा पेयः पेयौ पेयाः इति समान तत्र यदि सकर्मकः अस्ति चेत् तत्र त्रिषु लिङ्गेषु अकर्मकः अस्ति चेत् आकारान्त धातवः केवलम् उदाहरणाय आकारान्त धातु पेय दा यत् तत्र हा धातु यत् ज्ञा धातु यत् तत्र स्ना यत् तत्र स्था धातु यत् भवति
एवं तत्र पेय, तत्र पेय, देय, हेय, ज्ञेय, स्नेय, स्थेय इति आकारान्त धातूनां तत्र रूपाणि भवन्ति।